श्रेष्ठतमः महात्मा वेतालः कथमपि पराजेतव्यः एव इति विचिन्त्य त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा वृक्षम् आरुह्य शाखायां लम्बमानं शवं स्कन्धे आरोप्य अधः आगतवान्। ततः यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान् च। स च श्मशानमार्गः कण्टकाकीर्णः आसीत्। रात्रिश्च घोरान्धकारमयी वृष्टिमेघगर्जनयुक्ता भूतप्रेतपिशाचादीनां चीत्कारेण युक्तः नितरां भयावहाच्च आसीत्। तथापि त्रिविक्रमः निर्भीतः सन् अग्रे गच्छन् आसीत्। यदा श्मशानम् आसन्नं तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, भवान् तु विशालस्य साम्राज्यस्य शासकः। भवतः राज्ये ज्ञानिनः पण्डिताः शास्त्रज्ञाः च बहवः स्युः एव, किन्तु भवता लक्षितम् एव स्यात् यत् ते सर्वे समानाभिप्रायवन्तः न भवन्ति इति। एकं विषयम् अधिकृत्य विविधाभिप्रायाः यदा प्रकाशिताः भवन्ति तदा राज्ञा जागरूकतया भवितव्यम्। युक्तियुक्तः अभिप्रायः एव तेन पुरस्करणीयः। कदाचित् राजास्थाने अल्पज्ञानवन्तः अयोग्याः जनाः अपि विशेषपुरस्कारं प्राप्नुवन्ति। ते यत् वदन्ति तस्य आदरः क्रियमाणः दृश्यते। नयसागरराजस्य आस्थाने वस्तुतः एवम् एव प्रवृत्तम्। पुरस्कारानर्हः अपि विश्वनाथः नाम पण्डितः राजास्थाने पुरस्कृतः जातः। भवता अपि तथा न करणीयम् इति उद्देशेन नयसागर विश्वनाथयोः कथां विस्तरेण श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। प्राचीने काले नयसागरः नाम राजा भुवनगिरिराज्यं परिपालयति स्म। तस्मिन् राज्ये विश्वनाथः नाम कुलपतिः गुरुकुलं चालयति स्म। विश्वनाथः बहुशास्त्रपारङ्गतः आसीत्। अचिरात् एव आगत्य अहं द्रष्टव्यः इत्येषः दूतद्वारा प्रेषितः राज्ञः सन्देशः कदाचित् विश्वनाथेन प्राप्तः। राजादेशं शिरसा वहन् विश्वनाथः शिष्येण कनकशर्मणा सह राजधानीं प्रति प्रस्थितवान्। सायङ्कालपर्यन्तं प्रयाणं कृत्वा काशीपुरनामकं ग्रामं प्राप्य कस्याचित् धर्मशालायां वसन्तौ तौ रात्रिं यापितवन्तौ। रात्रौ कनकशर्मणा एका आश्चर्यकरी वार्ता प्राप्ता। तां सः गुरुम् उक्तवान्। अनन्तरदिने तौ ग्रामात् बहिः स्थितं सरोवरं प्रति गतवन्तौ। तत्र महान् जनसम्मर्दः आसीत्। सर्वेषां दृष्टिः सरोवरमध्ये स्थिते सिकताराशौ लग्ना आसीत्। विचारणातः ज्ञातं यत् श्रावणपूर्णिमादिने प्रतिवर्षं स्वामी विमलानन्दः सरोवरमध्यतः प्रत्यक्षीभूय जनान् आशीर्वाददानेन अनुगृह्णाति इति। एतस्य दृश्यस्य दर्शनस्य अनन्तरं विश्वनाथः कनकशर्मा च राजधानीम् उद्दिश्य गतवन्तौ। मार्गे तौ अरण्यस्थे एकस्मिन् कुटीरे वसन्तौ द्वितीयां रात्रिं यापितवन्तौ। स च आश्रमः तपस्विनः शरभमुनेः। आश्रमस्य प्राङ्गणे विशाले होमकुण्डे अग्निः ज्वलति स्म। आश्रमवासिनः उक्तवन्तः यत् श्वः प्रातः शरभमुनिः एतस्मिन् कुण्डे प्रवेशं करिष्यति, अतः एतत् सज्जीकृतम् इति। अनन्तरदिने प्रातः शरभमुनिः होमकुण्डं प्रविष्टवान्। घण्टां यावत् समाधिस्थितौ स्थित्वा कुण्डतः बहिः आगतवान् च। एतद् दृष्ट्वा सर्वे आश्चर्यचकिताः। होमकुण्डतः बहिः आगमनस्य अनन्तरं तस्य तपस्विनः शरीरं देवपुरुषस्य इव स्वर्णकान्त्या विराजते स्म। कनकशर्मा एतद् दृश्यं दृष्ट्वा नितरां सन्तुष्टः।
एतस्य दर्शनतः मम जीवनं धन्यं जातम् इति चिन्तितवान् सः। एतदनन्तरं तौ पर्वतान् नदीः च क्रममाणौ राजदुर्गनामकं ग्रामं प्राप्तवन्तौ। तस्य ग्रामस्य भूमिः शुष्का आसीत्। तस्मिन् वर्षे ग्रामे वृष्टिः अपि न जाता आसीत्। अतः ग्रामे क्षामः उत्पन्नः आसीत्। जनाः बुभुक्षया पिपासया च पीड्यमानाः आसन्। तदा रामेशः नाम युवकः कृषिकः ग्रामीणानां कष्टं निवारयितुं सङ्कल्पं कृतवान्। सः तरुणान् मेलयित्वा तेषु प्रेरणां पूरयित्वा आहारवितरणकेन्द्रम् आरब्धवान्। येषु ग्रामेषु समृद्धिः आसीत् तेभ्यः ग्रामेभ्यः आहारपदार्थाः सङ्गृहीताः। वितरणकेन्द्रद्वारा ते च निर्धनेभ्यः वितीर्णाः। एतादृशे एव काले विश्वनाथः कनकशर्मा च तं ग्रामं प्रविष्टवन्तौ आस्ताम्। तयोः पुरतः एव काचित् निर्धना वृद्धा महिला बुभुक्षाकारणतः दिवङ्गता। तस्याः रक्षणार्थं रमेशेन बहुधा प्रयत्नः कृतः। तथापि सः तां वृद्धां रक्षितुं न शक्तः। वृद्धायाः मरणं दृष्टवतः रमेशस्य नेत्राभ्याम् अश्रुधारा निर्गता। विश्वनाथः रमेशस्य प्रयत्नान् कोमलहृदयत्वं च प्रशंसन् उक्तवान्। रमेश, ग्रामीणानां हितार्थं भवान् स्वस्य कष्टानि अपरिगणय्य निस्वार्थभावनया अहोरात्रं कार्यं करोति यत् तत्तु नितरां श्लाघ्यम्। युवकानां प्रेरणास्रोतः जातः अस्ति भवान्। भवता क्रियमाणः कर्मयोगः महातपसः अपि श्रेष्ठतमः। मानवसेवा एव माधवसेवा इति। ततः सः रमेशम् अपृच्छत्। ग्रामस्य स्थितिं महाराजं निवेद्य राजकीयसाहाय्यं प्राप्तुं शक्यम् आसीत् खलु? किमर्थं भवता तथा नाकृतम् इति। तदा रमेशः विनयेन अवदत्, वयं क्षामसम्भावनां ज्ञात्वा महाराजं वस्तुस्थितिं निवेद्य साहाय्यं प्रार्थितवन्तः। किन्तु देशे एतादृशाः क्षामग्रस्ताः ग्रामाः बहवः स्युः। सर्वेभ्यः ग्रामेभ्यः साहाय्यदानेन क्लेशः स्यात् खलु? अतः महाराजेन किमपि न कृतम् इति। रमेशः यद्यपि विनयेन उक्तवान् आसीत् तथापि तदीयं वचनं विषादम् अभिव्यञ्जयति स्म। एतज्जानन् अपि विश्वनाथः किमपि न उक्तवान्। गुरुशिष्यौ ततः राजधानीं प्रति प्रस्थितवन्तौ। राजधान्यां विश्वनाथं तच्छिष्यं च महदादरेण स्वागतीकृतवान् राजा। विश्वनाथः मार्गे प्राप्तान् अनुभवान् महाराजं विस्तरेण निवेदयन् रमेशस्य ग्रामस्य स्थितिं रमेशस्य प्रयत्नान् च उक्त्वा तस्य ग्रामस्य कृते साहाय्यदानम् अवश्यं चिन्तनीयम् इति अभ्यर्थितवान्। विश्वनाथस्य कथनं समग्रं श्रुत्वा राजा अवदत्, न जाने अस्माकं देशे कियन्तः महात्मनः सन्ति इति। तेषु श्रेष्ठतमः कः इति निर्णयः वस्तुतः कठिनः। श्रेष्ठतमः महात्मा कः इति ज्ञातव्यम् इति मम इच्छा। तदर्थम् अधिकारिभिः काचित् आवली सज्जीकृता अस्ति। तां भवते दास्यामि। तां परिशील्य भवान् एव श्रेष्ठतमं महात्मनं चिनोतु इति। विश्वनाथः राज्ञा दत्ताम् आवलीं परिशील्य वदत्, महाराज, एतस्याम् आवल्यां बहूनां महात्मनां नामानि सन्ति। ते सर्वे महात्मनः एव इत्यत्र नास्ति सन्देहः। किन्तु तेषु महात्मसु श्रेष्ठतमः वस्तुतः तु सः कृषिकयुवा रमेशः एव, यस्य नाम अत्र नास्ति। कर्मयोगी सः प्रजाहितार्थम् आत्मानम् एव समर्पितवान् अस्ति। श्रेष्ठतमस्य महात्मनः तस्य साहाय्यदानं भवतः आद्यं कर्तव्यम् इति। बेतालः एवं कथाम् उक्त्वा वदत्, महाराज,
राजा नयनसागरः विश्वनाथं महापण्डितं सर्वशास्त्रकोविदं च मतवान् स्यात् नाम, किन्तु अहं चिन्तयामि यत् सः अज्ञानी युक्तायुक्तनिर्णये असमर्थः च इति। जले सञ्चारं कर्तुं समर्थम्, अग्निकुण्डे समाधिस्थितौ स्थातुं समर्थः च सः प्रयाणकाले प्रत्यक्षं दृष्टवान्। तादृश्यः अपूर्वाः सिद्धयः तपोबलं च बहूनां वर्षाणां प्रयत्नस्य फलम्। एतस्मात् सिद्धं यत् ते सर्वे महात्मनः इति। कृषिकार्यं तु सामान्यं, न तदर्थं तपोबलम् आवश्यकं न वा प्रयत्नः। एतत् सर्वं जानन् अपि विश्वनाथः किमर्थं वा सामान्यं किञ्चित् अनुभवरहितं कृषिकं श्रेष्ठतममहात्मत्वेन परिगणितवान्? किं सः अज्ञानी न? युक्तायुक्तविवेकः तस्य अस्ति इति किं भवान् अभिप्रैति? तस्य वचने राजा किमर्थम् आदरं प्रकाशितवान्? किं राजापि अविवेकी? मम एतेषां प्रश्नानाम् उत्तरं जानन् अपि यदि भवान् न वदेत्, तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः अवदत्, वेताल, भवता सूक्ष्मचिन्तनं न कृतम्। भवान् हठयोगिनः विमलानन्दस्य शरभमुनेश्च सिद्धिप्रदर्शनं श्रुत्वा व्यामुग्धः अस्ति सामान्यः जनः इव। शरभमुनिसदृशाः तपसा सिद्धिं प्राप्तवन्तः स्युः, किन्तु किं तेन? तां सिद्धिं प्रदर्श्य सामान्यजनेषु आश्चर्यं जनयित्वा ततः स्वार्थं सम्पादयन्ति ते। स्वार्थसम्पादनार्थम् एव सिद्धिप्रदर्शनम्। यथा रमेशः निस्वार्थभावनया अहोरात्रं परिश्रमं कृत्वा जनानां हितार्थं कार्यं कृतवान्, तथा कदापि कर्तुं न शक्नुवन्ति ते सिद्धिप्रदर्शकाः। जनानां प्राणरक्षणादिकं कदापि न चिन्तयन्ति ते। यदि कदाचित् चिन्तयेयुः तर्हि अपि तादृशं कार्यं सर्वथा कर्तुं न शक्नुवन्ति ते। चमत्कारप्रदर्शनेन जनानां वशीकरणं, प्रसिद्धिसम्पादनम् इत्यादिषु एव आसक्तिः तेषाम्। एतादृशानां स्थित्या समाजस्य किं वा प्रयोजनम्? मानवसेवा एव माधवसेवा इति रमेशेन यथा चिन्तितं, तथा यदि देशे केचन चिन्तयेयुः तर्हि देशः सुसमृद्धः स्यात्। अतः रमेशः श्रेष्ठतमः महात्मा इत्यत्र नास्ति सन्देहः। एतत् सर्वं मनसि निधाय एव पण्डितः विश्वनाथः निर्णयं कृतवान्। विश्वनाथवर्यस्य एतादृशं निर्णयसामर्थ्यम् अस्ति इत्यतः एव राजा तस्मिन् आदरं प्रकटितवान् इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः दृश्यः भूत्वा यथा पूर्वं वृक्षस्य शाखाम् अवलम्बितवान्।